अंजनी पुत्र सुप्रजा आंजनेय पूर्वा संध्या प्रवर्तते उत्तिष्ठ मुनित पराक्रमाग्रज कर्तव्यं दैवमाह्निकम् उत्तिष्ठोत्तिष्ठ श्री पवन सुत उत्तिष्ठ श्री रामदूत उत्तिष्ठ वीर हनुमंत त्रैलोक्यं मंगलं कुरु प्रातः स्मरामि हनुमंत अनंत वीर श्रीरांबुज चंचरीकम् आंजनेय महावीरो हनुमा मारुतात्मजः श्री आंजनेय तव सुप्रभातम् मनोजपम् मारुत तुल्य वेगम् जितेन्द्रिय बुद्धिमतां वरिष्ठं वाताभ्नजं वानराः योध मुख्यम श्रीरामदूतम शिरसा नमामि श्री आंजनेय तव सुप्रभातम् जय हो हनुमा जय हो अंजनी पुत्र भूत प्रेत पिशाच विकट नहि आवै महावीर जब नाम सुनावै मयोपदिष्ट शिष्याय तुभ्यम् पवन नंदन नमस्ते नमस्ते वीर हनुमा श्री आंजनेय तव सुप्रभातम् बृहद्धम बृहत्पादो बृहन्मूर्धा बृहत्सपः बृहत्कर्णो बृहन्नासो बृहन्नेत्रो बृहत्कणः नमस्ते नमस्ते श्रीरामदूता नमस्ते श्रीवीर हनुमा श्री आंजनेय तव सुप्रभातम् अंजनी गर्भ संभूत कपीन्द्र सचिदोत्तम राम प्रिय नमस्तुभ्यं हनुमान रक्ष सर्वदा जय हो श्री वीर गंभीर जय हो पराक्रमाग्रज श्री आंजनेय तव सुप्रभातम् बुद्धिर्फलं यशोधैर्यं निर्भयत्य मरोगता अजाध्यं वाक्रुडत्वं च हनुमत्स्मरणात् भवेत् जय हो हनुमा जय हो हनुमा श्री आंजनेय तव सुप्रभातम् हनुमान् शृणु वक्ष्यामि वेदांत स्थिति मञ्जुसाः निश्वास भूता मे विष्णोद्वेदा जातस्व विस्तराः मिमे सुकत्रिलवत्वेदे वेदांत सुप्रितश्च श्री आंजनेय तव सुप्रभातम् आंजनेयो महावीरो हनुमा मारुतात्मजम् तत्वज्ञान प्रद सीता दैवी मुद्रा प्रदायक रामदूतो लोकबंधो अंतरात्मा मनोरथो श्री आंजनेय तव सुप्रभातम् हनुमता वेग तवाकंपितास्तेन गोत्तमा पुष्पपन्न भवान्यासं मुमुचुः पुष्पशालिनी नमस्ते श्रीरामदूता नमस्ते श्रीवीर हनुमा श्री आंजनेय तव सुप्रभातम् श्री सीता राम लक्ष्मण भरत शत्रुघ्न हनुमान समेत श्री रामचंद्र परब्रह्मणे नमः जय जय हनुमा जय जय श्री रामदूत श्री अंजनी पुत्र तव सुप्रभातम् दानरान् दानरक्रौष्ट इदं वचनम् अब्रवीत् यथा राघव निर्मुक्त सरस्वशन विक्रम श्री रामदूतं शिरसा नमामि श्री आंजनेयं तव सुप्रभातम् गोष्पदीकृत वाराणसीं मशकीकृत राक्षसं रामायण महामाला रत्नं वंदे जय जय रामदूता जय जय पवनसुता श्री आंजनेय तव सुप्रभातम्
वायुपुत्रो महाबलः रामेष्टः पल्गुणसकः पिंगाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः
रामेष्टः पल्गुणः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः पल्गुणः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः पल्गुणः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः पल्गुणः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः पल्गुणः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः पल्गुणः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः पल्गुणः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः पल्गुणः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः
रामेष्टः फल्गुनः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनः सकः पिङ्गाक्षो मित्रविक्रमः उददिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापाकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् प्रसन्नाङ्गरागं प्रभाकाञ्चनाङ्गम् जगद्भीतशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं
भजे वायुपुत्रं पवित्रात्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चंद्रिकाकुंदमंदारहासं भजे संततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसंग्रामसीमाहताक्षं भजे रामनामातिसंप्राप्तरक्षं कृताभीलनादक्षितक्षिप्तपादं घनक्रांतभृंगं कटिस्तोरुजांगं वियद्व्याप्तकेशं भुजाश्लेषितास्मं जयश्री समेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं चलद्वालघातं भ्रमचक्रवालं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चांजनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषी समारोपणामित्रमुख्ये खगानां गगानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे घनद्रन्त्रजन्धारिदम्भोलिभारं गणद्धन्तनिद्धूतकालोग्रदन्तं पदागातभीताब्दिभूतादिवासं रणक्षोनिदक्षं भजे पिङ्गलाक्षं महाग्राहपीडा महोत्पातपीडा महारोगपीडा महातीव्रपीडा हरत्यस्तुते पादपद्मानुरक्त नमस्ते कपिश्रेष्ठ रामप्रियाय जरा भारतो भूरि पीडां शरीरे निराधारनारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्री हनु प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं जायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्ववाहाय तुभ्यं नमस्ते महावज्र देहाय तुभ्यं नमस्ते परिभूत सूर्याय तुभ्यं नमस्ते कृतामर्त्य कार्याय तुभ्यं नमस्ते सदा ब्रह्मचार्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिंगलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषे विपाचार्धरात्रेऽपि मत्यः पठन्नस्यतोऽपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति
सदा सर्वदा राम भक्तिं प्रयाति, सदा सर्वदा राम भक्तिं प्रयाति। प्रसन्नांगरागं प्रभाकांचनांगं जगद्भीतसौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चंद्रिकाकुंदमंदारहासं भजे संततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसंग्रामसीमाहताक्षं भजे रामनामातिसंप्राप्तरक्षं कृताभीलनादक्षितक्षिप्तपादं घनक्रांतभृंगं कटिस्थोरुजांगं वियद्व्याप्तकेशं भुजाश्लेषितास्मं जयश्री समेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं चलद्वालघातं भ्रमचक्रवालं चलद्वालघातं भ्रमचक्रवालं कटोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चांजनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषी समारोपणा मित्रमुख्ये खगानां गगानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे घनद्रन्त्रजण्ढारिदम्भोलिभारं गणद्धन्तनिद्धूतकालोग्रदन्तं पदागातभीताब्धिभूतादिवासं रणक्षोनिदक्षं भजे पिंगलाक्षं महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय जरा भारतो भूरि पीडां शरीरे निराधारनारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्री हनु प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं जायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्ववाहाय तुभ्यं नमस्ते महावज्र देहाय तुभ्यं नमस्ते परिभूत सूर्याय तुभ्यं नमस्ते कृतामर्त्य कार्याय तुभ्यं नमस्ते सदा ब्रह्मचार्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिंगलाक्षाय तुभ्यं
नमस्ते सदा राम भक्ताय तुभ्यं। हनुमद्भुजंग प्रयातं प्रभाते प्रदोषे विपाचार्धरात्रेपि मत्यः पटन्नस्यतोपि प्रमुक्तो घजालो सदा सर्वदा राम भक्तिं प्रयाति सदा सर्वदा राम भक्तिं प्रयाति सदा सर्वदा राम भक्तिं प्रयाति। प्रसन्नांगरागं प्रभाकांचनांगं जगद्भीतसौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं भजे पावनं भावनानित्यवासं भजे बालभानुप्रभाचारुभासं भजे चंद्रिकाकुंदमंदारहासं भजे संततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षं भजे घोरसंग्रामसीमाहताक्षं भजे रामनामातिसंप्राप्तरक्षं कृताभीलनादक्षितक्षिप्तपादं घनक्रांतभृंगं कटिस्थोरुजांगं वियद्व्याप्तकेशं भुजाश्लेषितास्मं जयश्री समेतं भजे रामदूतं चलद्वालघातं भ्रमचक्रवालं चलद्वालघातं भ्रमचक्रवालं चलद्वालघातं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जजाण्डं महासिंहनादाद्विशीर्णत्रिलोकं भजे चांजनेयं प्रभुं वज्रकायं रणे भीषणे मेघनादे सनादे सरोषी समारोपणा मित्र मुख्ये खगानां गगानां सुराणां च मार्गे नटन्तं समन्तं हनुमन्तमीडे घनद्रन्त्रजण्ढारिदम्भोलिभारं गणद्धन्तनिद्धूतकालोग्रदन्तं पदागातभीताब्धिभूतादिवासं रणक्षोनिदक्षं भजे पिङ्गलाक्षं महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय जरा भारतो भूरि पीडां शरीरे निराधारनारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्री हनु प्रभो मे दयालो। महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं जायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहाय तुभ्यं
नमस्ते महावज्र देहाय तुभ्यं, नमस्ते परीभूत सूर्याय तुभ्यं, नमस्ते कृतामर्त्य कार्याय तुभ्यं, नमस्ते सदा ब्रह्मचार्याय तुभ्यं, नमस्ते सदा वायुपुत्राय तुभ्यं, नमस्ते सदा पिंगलाक्षाय तुभ्यं, नमस्ते सदा रामभक्ताय तुभ्यं, हनुमद्भुजंग प्रयातं प्रभाते प्रदोषे विपाचार्धरात्रेपि मर्त्यः पटन्नस्यतोपि प्रमुक्तो घजालो सदा सर्वदा रामभक्तिं प्रयाति, सदा सर्वदा रामभक्तिं प्रयाति, सदा सर्वदा रामभक्तिं प्रयाति। प्रसन्नांगरागं प्रभाकांचनांगं जगद्भीतसौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं पवित्राप्तमित्रं, भजे पावनं भावनानित्यवासं, भजे बालभानुप्रभाचारुभासं, भजे चंद्रिकाकुंदमंदारहासं, भजे संततं रामभूपालदासं, भजे लक्ष्मणा प्राणरक्षाति दक्षं, भजे तोषितानेकगीर्वाणपक्षं, भजे घोरसंग्रामसीमाहताक्षं, भजे रामनामातिसंप्राप्तरक्षं, कृताभीलनादक्षितक्षिप्तपादं घनक्रांतभृंगं कटिस्थोरुजांगं वियद्व्याप्तकेशं भुजाश्लेषितास्मं जयश्रीसमेतं भजे रामदूतं, चलद्वालघातं भ्रमचक्रवालं, चलद्वालघातं भ्रमचक्रवालं, चलद्वालघातं भ्रमचक्रवालं, कठोराट्टहासं प्रभिन्नाब्जजाण्डं, महासिंहनादाद्विशीर्णत्रिलोकं, भजे चांजनेयं प्रभुं वज्रकायं, रणे भीषणे मेघनादे सनादे सरोषी समारोपनामित्रमुख्ये खगानां गगानां सुरानां च मार्गे नटन्तं समन्तं हनुमन्तमीडे, घनद्रन्त्रजंधारिदंभोलिभारं गणद्धन्तनिद्धूतकालोग्रदन्तं पदागातभीताब्धिभूतादिवासं रणक्षोनिदक्षं भजे पिंगलाक्षं, महाग्राहपीडां महोत्पातपीडां महारोगपीडां महातीव्रपीडां हरत्यस्तुते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय, जरा भारतो भूरि पीडां शरीरे निराधारनारूढगाढप्रतापी, भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्री हनु प्रभो मे दयालो।
महायोगिनो ब्रह्मरुद्रादयोवा न जानन्ति तत्त्वं निजं राघवस्य कथं जायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते नमस्ते महासत्ववाहाय तुभ्यं नमस्ते महावज्र देहाय तुभ्यं नमस्ते परिभूत सूर्याय तुभ्यं नमस्ते कृतामर्त्य कार्याय तुभ्यं नमस्ते सदा ब्रह्मचार्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिंगलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं हनुमद्भुजंग प्रयातं प्रभाते प्रदोषे विपाचार्धरात्रेपि मत्यः पटन्नस्यतोपि प्रमुक्तो घजालो सदा सर्वदा राम भक्तिं प्रयाति सदा सर्वदा राम भक्तिं प्रयाति सदा सर्वदा राम भक्तिं प्रयाति शक्ति वे लो
जनलोना नी
श्री हनुमा जग मेले देवा जय जय वीरा जगमंतरी वे हनुमा श्री राम दूता वीरांजनेया अभय मेचे हनुमा भक्ति वीनी वे शक्ति वीनी वे लोकाल काचे हनुमा जय हनुमंते जय मई बच्चे जगदे कवीरा श्री हनुमा जग मेले देवा जय जय वीरा जगमंतरी वे हनुमा
नाचे हनुमा।
వరమిచ్చి హనుమా భక్తివి నీవై శక్తివి నీవై లోకాల కాచే హనుమా
करींद्र कराभिघाता निष्पीड्य मानव पुष सकलार्तिनाश प्राण प्रयाण भव भीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलंबम् संसार सर्प विष दुष्ट भयोग्र तीव्र दंष्ट्राकराल विष दग्ध विनष्ट मूर्ते नागारी वाहन सुदाब्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलंबम् संसार वृक्ष बीज मनंत कर्म शाखायुतं कर्णपत्रमनंगपुष्पम् आरुह्य दुःख फलित चकेत दयालो लक्ष्मी नृसिंह मम देहि करावलंबम् संसार सागर विशाल कराल काल नक्रग्रह ग्रहसित निग्रह विग्रहस्य व्यग्रस्य राग निचयोर्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलंबम् संसार सागर निमज्जन मुह्यमानं दीनं विलोकय विभो करुणानिधे मां प्रह्लाद खेद परिहार परावतार लक्ष्मी नृसिंह मम देहि करावलंबम् चरतो मुरारे मारोग्र भीकर मृग प्रचुरार्तितस्य आर्तस्य मत्सर निदाघ सुदुःखितस्य लक्ष्मी नृसिंह मम देहि करावलंबम् भटा बहुतर्चयन्त कर्षन्ति यत्र भवपाश शतैर्युतं मां एकाकिनं परवशं चकितं दयालो लक्ष्मी नृसिंह मम देहि करावलंबम् लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञो मधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलंबम् चक्रमपरेण करेण शंख मन्येन सिंधुतनयामवलंब्य तिष्ठन् वामेतरेण वरेण
లక్ష్మీ నృసింహ మమ దేహి కరావలంబం అంధస్య మేరుత వివేక మహాధనస్య నామధేయైః మోహాంధకారకుహరే వినిపాతి తస్య లక్ష్మీ నృసింహ మమ దేహి కరావలంబం ప్రహ్లాద నారద పరాశరా పుండరీక వ్యాసాది భాగవత పుంగవ పృన్నివాస భక్తానురక్త పరిపాలన పారిజాత లక్ష్మీ నృసింహ మమ దేహి కరావలంబం సింహచరణాబ్జ మధువ్రతేన స్తోత్రం కృతం శుభకరం భువి శంకరేణ ఏతత్ పఠ